हवे हवे सर्वं सुरमिन्द्रं भयामि सत्रं पुरोहितमिन्द्रं स्वस्तिन भगवादतीन्द्रम् इन्द्रादिदेवपाळेभ्यो य पटपरिमावाहयामि या गच्छे तिष्ठ अत्राधिष्ठानं कुरुत पूजां गृहाण ओं जस्य प्राणः पशस प्रविष्टुतवनं विश्रामनैरितस्ते आत्मन्वांशुतन्विताग्निं गच्छ स्वर्जमानाय बिन्द ओं जनघाता बृहस्पते रुद्रस्य चाशवपत् जनतेव पामि ब्रह्मणा जीवात विधिवनाय ओं गां ह्रीं क्रूं जं रं लं बं सं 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 भूर्भुवस्वः भूर्भुवस्वः सावित्रिभिः भूर्भुवस्वः इन्द्रदस्य यः प्राण यो जीवतु सुखं चिरं तिष्ठन्तु स्वाहा ओं अस्य प्राणाः प्रतिष्ठन्तु अस्य प्राणचरन्तु च अस्मै देवता संकाय मामोति न कश्चन ओं मनोर्जति सुतमनरिष्णुं सदा विश्वदेवा स्वयमादयन्तामो प्रतिष्ठा ओं ओं त्रातारमिन्द्र भवितारं दहाभ्यभिन्द्र इन्द्र जमनरुत वरुण दिग वायु पायु दश दिग पाळेभ्यो यः पेटपरिमावाहयामि स्तनासन पादासन पाद्यं वर्धं स्वागन्ध पुष्पधूपदीप अक्षत पंचामृत नैवेद्यं स्वाहा। प्रार्थना फुलधर ओं आयुर्देहि सुसौर्देहि श्रं देहि त्वमेव च पुत्रपुत्रपौत्रं।